ओम श्री गणेशाय नमः। श्री सूर्य कवच स्तोत्रम्। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः। जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः। जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः। जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं
स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः। घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः
जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वा मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके
दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं
शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु
श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे शुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे शुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे शुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। प्रणुष्य मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे शुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा
सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। तणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद्दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासुरेश्वरः घ्राणं धर्मद्रणी पातु वदनं वेदवाहनः जिह्वां मे मानदा पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।